राधेकृष्ण। ओं श्री गुरुभ्यो नमः। श्रीमन्नारायणीयं दशकम् 8। नैमित्तिकप्रलयः नाभिकमलात् ब्रह्मण आविर्भावच। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यवेधान् सृष्टिं चक्रे पूर्वकल्पोपमाणां सोऽयं चतुर्युगसहस्रमिदान्यहानि तावन्मिताश्च रजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्रह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्ति तदा विसृष्टिः। पञ्चाशतप्तमधुना स्ववयोर्तरूपम् एकं परातमधिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितात् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान्। दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलील्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास विश्वम्। तवैव वेशे फणिराजशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताखिलाधौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिल जीवदाम्ना चतुर्युगानां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्रबोधय त्वां किल विश्वनाथ। विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकान् अखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु तदा तदृष्टिम् तदस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमाणं तदेततम्बोरुहकुट्मलं ते कलेभरातोयपदे प्ररूढं बहिर्निरीतं परितः स्फुरद्भिः स्वधामभिर्त्वान्तमलं न्यकृन्दत्। सम्पुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे स पद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धा किल वेदराशिः। अस्मिन् परात्मन्ननुपात्मकल्पे त्वमित्तमुत्थापितपद्मयोनिः अनन्तभूमामरोगराशिं निरुन्दिवातालयवास विष्णो। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। सर्वत्र गोविन्दनाम सङ्कीर्तनं गोविन्द गोविन्द। राधेकृष्ण।